श्रीगुरुभ्यो नमः। श्रीहनुमत्कवचम्। एकदा सुखमासीनं शङ्करं लोकशङ्करं प्रपच्छ पार्वती भक्त्या कर्पूरधवलं शुभं। श्रीपार्वत्युवाच भगवन् देवदेवेश शम्भो शङ्कर शाश्वता महादेव जगन्नाथ शिव विश्वार्तिहारका संग्रामे संकटे घोरे भूतप्रेतादिके भये दुःखदावाग्निसन्तापे बन्धने व्याधिसङ्कुले दारिद्र्ये महति प्राप्ते कुष्ठुरोगे ज्वरे भ्रमे चातुर्थिके सन्निपाते वाते पित्ते कफे तथा शोकाकुलेषु मर्त्येषु केन रक्षा भवेद्ध्रुवम् उल्लङ्घ्य सिन्धोः सलीलं यश्चोकवह्निं जनकात्मजायाः आदाय तेनैव ददाह लङ्कां नमामि तं प्राञ्जलिराञ्जनेयं मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शिरसा नमामि। अस्य श्रीहनुमत्कवचस्तोत्रमहामन्त्रस्य श्रीरामचन्द्र ऋषिः वीरहनुमान् देवता अनुष्टुप्छन्दः श्रीरामदूतप्रीत्यर्थे जपे विनियोगः। श्रीरुद्र उवाच शृणु देवि प्रवक्ष्यामि लोकानां हितकाम्यया विभीषणाय रामेण प्रेम्णा दत्तं च यत्पुरा कवचं कपिनाथस्य वायुपुत्रस्य धीमतः तद्गुह्यं तं प्रवक्ष्यामि विशेषात् शृणु सुन्दरी उद्यदादित्यशङ्कासमुदारभुजविक्रमं कन्दर्पकोटिलावण्यं सर्वविद्याविशारदं श्रीरामहृदयानन्दं भक्तकल्पमहीरुहम् अभयं वरदं दोर्भ्यां कलये मारुतात्मजं श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तस्तुल्यं रामनामवरानने ध्यानं हनुमानञ्जनासूनुर्वायुपुत्रो महाबलः रामेष्टः फल्गुणः सखः पिङ्गाक्षोमितविक्रमः उदधिक्रमणश्चैव सीताशोकविनाशनः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशैतानि नामानि कपीन्द्रस्य महात्मनः स्वापकाले पठेन्नित्यं यात्राकाले विशेषतः तस्य मृत्युभयं नास्ति सर्वत्र विजयी भवेत् स्फाटिकाभं स्वर्णकान्तिं द्विभुजं च कृताञ्जलिं कुण्डलद्वयसंशोभिमुखां भोजं हरिं भजे आञ्जनेयमतिपाटलाननं काञ्चनाद्रिकमनीयविग्रहं पारिजाततरुमूलवासिनं भावयामि पवमाननन्दनं यत्र यत्र रघुनाथकीर्तनं तत्र तत्र कृतमस्तकाञ्जलिं बाष्पवारि परिपूर्णलोचनं मारुतिं नमत राक्षसान्तकं विजयं लभते सत्यं परं सौख्यमवाप्नुयात् भूतप्रेतपिशाचादिब्रह्मराक्षसदर्शने सिंहव्याघ्रभये प्राप्ते शस्त्रास्त्रपञ्जरे दुःखे महारणे चैव पिशाचग्रहपातके शतवारं पठेन्नित्यं मण्डलं भक्तितत्परः सर्वसौख्यमवाप्नोति त्रिसन्ध्यं रामपोषितः अपराजितपिङ्गाक्ष नमस्ते रामपूजिता प्रस्थानं च करिष्यामि सिद्धिर्भवतु मे सदा आयुः प्रज्ञां यशो लक्ष्मीं श्रद्धां पुत्राः सुशीलताम् आरोग्यं देहि सौख्यं च कपिनाथ नमोऽस्तु ते दीने मयि दयां कृत्वा मम दुःखं निवारय ऐश्वर्यं पुत्रलाभं च लक्ष्मीं देहि सदा प्रभो त्वत्पादपङ्कजद्वन्द्वं विना नान्यं भजाम्यहं न्यूनातिरिक्तं यत्किञ्चित् तत्सर्वं क्षन्तुमर्हसि
माता त्वं च पिता त्वं च गुरुस्त्वं च प्रभुर्मम त्वामेव शरणं प्राप्तं रक्ष मां करुणानिधे नानाविघ्नांश्च रोगांश्च नाशय त्वं सदा मम त्रिलक्षं हनुमन्नाम यो जपेद्भक्तितत्परः राजद्वारे महाघोरे भयं चैवारिसङ्कटे ब्रह्मराक्षसभूतानां भयलेशो न विद्यते इति శ్రీమద్హనుమత్కవచం. నా ఈ ప్రయత్నం మీకు నచ్చినట్లయితే భక్తి అన్లిమిటెడ్ ఛానల్ని సబ్స్క్రైబ్ చేసుకుని మీ అభిప్రాయాలను కామెంట్స్ రూపంలో తెలియజేయండి.